श्री सरस्वती द्वादश नाम स्तोत्रम्। शुक्लाम्ब्रं विचारसारपरमाम् आद्यं जगद्व्यापिनीं वीणापुस्तकधारिणीं भयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां च दधती पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। ॐ सरस्वती त्वयिं दृष्ट्वा वीणापुस्तकधारिणीं हंसवाहसमायुक्तं विद्यादानकरी मम। प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहिनी पञ्चमं जगति ख्याता षष्ठं वागीश्वरी तथा कौमारी सप्तमं प्रोक्ता अष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं शूद्रघण्टा द्वादशं भुवनेश्वरी ब्राह्मी द्वादश नामानि त्रिसन्ध्यं यः पठे नरः सर्वसिद्धिकरी तस्य प्रसन्ना परमेश्वरी सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती। इति सरस्वती द्वादशनाम स्तोत्रं सम्पूर्णम्।